नमस्कारः मित्राणि। अद्य वयं तृणबदरं फलानि आनीतवन्तः। अहमत्र जम्बीररसं भर्जनविक्षारं च जले योजयित्वा तृणबदरं फलानि प्रक्षालयन्ती अस्मि। अत्र द्विकटोरापद्धतिम् उपयुज्य चाकलेहं द्रवीकुर्वती अस्मि। प्रथमतः चुल्लिकायाः उपरि एकस्मिन् पात्रे जलं क्वथितुं स्थापितवती अस्मि। नन्तरं क्वथितजलस्य उपरि एकस्यां काचककटोरायां कृष्णचाकलेहं श्वेतचाकलेहं च द्रवीकुर्वती अस्मि। इदानीं चाकलेहः द्रवीकृतः अस्ति। इदानीं तृणबदरचाकलेहः सिद्धः अस्ति। तृणबदरं फलानि कर्तयित्वा द्रवीकृतं चाकलेहम् उपरि स्थापयित्वा खादितव्यम्। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।